ॐ श्री परमात्मने नमः। अथ दशमोऽध्याय। श्रीभगवानुवाच। भूय एव महाबाहो शृणु मे परमं वच यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। न मे विदुसुरगणा प्रभवं न महर्षय। अहमादिर्हि देवानां महर्षीणां च सर्वशः। यो मामजमनादिं च वेत्ति लोकमहेश्वरम्। असम्मूढः समर्त्येषु सर्वपापैः प्रमुच्यते। बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः। सुखं दुःखं भवो भावो भयं चाभयमेव च। अहिंसा समता तुष्टि स्तपोदानं यशो यशः। भवन्ति भावभूतानां मत्त एव पृथग्विदा। महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा। मद्भावा मानसा जाता येषां लोक इमाः प्रजाः। एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः। सोऽविकम्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते। इति मत्वा भजन्ते मां बुधा भावसमन्वितः। मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं। कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं। ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थ महमज्ञानजं तम। नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। अर्जुन उवाच। परं ब्रह्म परं धाम पवित्रं परमं भवान्। पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम्। आहुत्स्वामृषयः सर्वे देवर्षि नारदस्तथा। असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। सर्वमेतद्रतं मन्ये यन्मां वदसि केशव। न हि ते भगवन् व्यक्तिं विदुर्देवान दानवाः। स्वयमेवात्मनात्मानं वेत्थ त्वं पुरुषोत्तम। भूतभावन भूतेश देवदेव जगत्पते। वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः। याभिर्विभूतिभिर्लोकान् निमास्त्वं व्याप्य तिष्ठसि। कथं विद्यामहं योगिं स्त्वां सदा परिचिन्तयन्। केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया। विस्तरेणात्मनो योगं विभूतिं च जनार्दन। भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। श्रीभगवान् उवाच। हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः। प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे। अहमात्मा गुडाकेश सर्वभूताशयस्थितः। अहमादिश्च मध्यं च भूतानामन्त एव च। आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान्। मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि। वेदानां सामवेदोऽस्मि देवानामस्मि वासवः। इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना। रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां। वसूनां पावकश्चास्मि मेरुः शिखरिणामहं। पुरोदशां च मुख्यं मां विद्धि पार्थ बृहस्पतिं। सेनानीनामहं स्कन्द सरसामस्मि सागरः। महर्षीणां भृगुरहं गिरामस्मेकमक्षरं। यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः। अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः। गन्धर्वाणां चित्ररथः। सिद्धानां कपिलो मुनिः। उच्चैस्रवसमश्वानां विद्धि माममृतोद्भवम्। ऐरावतं गजेन्द्राणां नराणां च नराधिपम्। आयुधानामहं वज्रं धेनूनामस्मि कामधुक्। प्रजनश्चास्मि कन्दर्प सर्पानामस्मि वासुकिः। अनन्तश्चास्मि नागानां वरुणो यादसामहं। पितॄणामर्यमा चास्मि यमः संयमतामहं। प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं। मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां। पवनः पवतामस्मि रामः शस्त्रभृतामहं। जशानां मकरश्चास्मि स्रोतसामस्मि जाह्नवी। सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन। अध्यात्मविद्याविद्यानां वादः प्रवदतामहम्। अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च। अहमेवाक्षयः कालो धाताहं विश्वतो मुखः। मृत्युः सर्वहरश्चाह मुद्भवश्च भविष्यताम्। कीर्तिः श्रीर्वाक्च नारीणां स्मृतिर्मेधा धृतिक्षमः। बृहत्साम तथा साम्नां गायत्री छन्दसामहं। मासानां मार्गशीर्षोः मृतूनां कुसुमाकरः। द्यूतं छलयतामस्मि तेजस्तेजस्विनामहं। जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्वतामहं। वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः। मुनीनामप्यहं व्यासः कवीनामुशना कविः। दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां। मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं। यच्चापि सर्वभूतानां बीजं तदहमर्जुन। न तदस्ति विना यस्यान् मया भूतं चराचरं। नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप। एष तुद्देशतः प्रोक्तो विभूतिर्विस्तरो मया। यद्यद्विभूतिमत्सत्त्वं श्रीमदुर्जितमेव वा। तत्तदेवावगच्छत्वं मम तेजोषसम्भवम्। अथवा बहुनैतेन किं ज्ञातेन तवार्जुन। विष्टभ्याहमिदं कृत्स्नमेकांशेन स्थितो जगत्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः।